ఎడదీకు నువ్వు చెయ్యి सरस्वती जलनिष्ठावेन वस्त्रदारणीं अंशवान् समायुक्तं विच्छादानकलीयमां प्रथमं पादीनामानिति हृदयं शान्ताये युक्तं स्वाहा अंशं जगत्या तापसं पादीनां भगवान् सत्यं तास्तं मदारणीं अहं सुत्रास्त्रि दानस्वं अदायिने एतासं शोषकं दासा वयस्करी धर्मे वासनामानि सुन्दं जपयेतं सर्वसिद्धि रोसित तत्तस्मरेश्वरीं सामे वचनाभ्यगम अवसस्वतीं श्री महाश्री महाकाय महासरस्वत्या महासरस्वतीं तस्या महासरस्वतीं प्रेक्षत्वं కొన్ని పువ్వులు